ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्मः। तद्धितप्रकरणम् अस्माभिः पठ्यमानं वर्तते। तत्र गतपाठः अस्माकं तद्धितेषु प्राग्वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्य 11 पाठः प्रवृत्तः, अपि च अन्तिमः पाठः सः प्रवृत्तः। तस्मिन् अन्तिमे पाठे वयं सर्वादौ तत्र सूत्रं पठितवन्तः। तद्धि एवं भक्तादनन्यतरस्याम् इति। तत्र भक्त इत्यस्मात् शब्दात् अण इति प्रत्ययः भवति। तदस्मै दीयते नियतम् इत्यस्मिन् अर्थे इति तस्य अर्थः दृष्टः। भक्तम् अस्मै दीयते भाक्तः इति रूपमपि भवति, भाक्तिकः इत्यपि च रूपं भवति। तदनन्तरम् अग्रिमं सूत्रम् अस्माभिः तत्र पठितं, तत्र नियुक्तः इति। तत्र तस्य च अर्थः अस्माभिः दृष्टः। नाम तत्र नियुक्तः इत्यस्मिन् अर्थे सप्तम्यन्तात् ठक् प्रत्ययः भवति। आकरे नियुक्तः आकरिकः इति तत्र उदाहरणं दृष्टं। तदनन्तरम् अगारान्तात् ठन् इति सूत्रेण अगारान्तशब्दात् ठन् इति प्रत्ययः भवति इत्युक्तं। तत्र नियुक्तः इत्यस्मिन् अर्थे। अतः देवागारे नियुक्तः देवागारिकः इति रूपं तत्र अस्माभिः साधितं। तदनन्तरम् अध्यायन्यदेशकालात् इति तत्र अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र निषिद्धदेशकालवाचकात् ठक् स्यात् अध्येत्रार्थे गम्यमाने अध्येतरि इति। तत्र श्मशाने अधीते श्माशानिकः इत्येकम् उदाहरणं, चतुर्दश्याम् अधीते चातुर्दशिकः इति च अपरम् उदाहरणम् अस्माभिः साधितं। ततः परं कठिनान्तप्रस्तारसंस्थानेषु व्यवहरति इति सूत्रं पठितं। तत्र कठिनान्तात् शब्दात्, प्रस्तारशब्दात्, संस्थानशब्दात् च व्यवहरति, तत्र व्यवहरति इत्यस्मिन् अर्थे प्रत्ययः भवति ठक् इति सूत्रस्य अर्थः पठितः। वंशकठिने व्यवहरति वांशकठिनिकः। तत्र वंशाः वेणवः नाम वंशाः वेणवः अर्थात् कठिनाः भवन्ति। नाम वंशाः अर्थात् वेणवः ते कठिनाः भवन्ति अस्मिन् देशे, सः देशः वंशकठिनो देशः भवति। तस्मिन् या क्रिया यथा अनुष्ठेया तां तथैव अनुतिष्ठति इति अर्थः भवति। तत्र वांशकठिनिकः इत्यस्य शब्दस्य यतः तत्र व्यवहरति एवं रीत्या खलु तत्र सूत्रार्थः उच्यते। एवमेव प्रस्तारे व्यवहरति प्रास्तारिकः, संस्थाने व्यवहरति सांस्थानिकः इति तत्र उदाहरणम्, इमानि उदाहरणानि अस्माभिः साधितानि। तत्र अग्रे निकटे वसति इति सूत्रम् अग्रिमं पठितं। तत्र निकटे वसति इत्यस्मिन् अर्थे निकटशब्दात् ठक् प्रत्ययः भवति। नैकटिकः भिक्षुः इति उदाहरणं तत्र साधितं। तदनन्तरम् आवसथात् ष्ठल् इति सूत्रम् अग्रिमं पठितम्। आवसथ इति शब्दात् तत्र ष्ठल् इति प्रत्ययः भवति, अतः आवसथे वसति। तत्र इत्यर्थे आवसथ इत्यस्मात् ष्ठलि सति आवसथिकः इति रूपं भवति। षित्वात् तत्र स्त्रियां ङेष् भवति, आवसिथिकी इति रूपं सिद्धं भवति। एतावद् विवरणानन्तरं नाम इदम् अन्तिमं सूत्रमस्माभिः पठितं। ततः अत्र श्लोकवार्तिकम् इति आकर्षात् ष्ठलिसूत्रे भाष्ये यत् पठितं
तद् अत्रापि ग्रन्थकारेण उक्तम्। वार्तिकञ्च एवम् आकर्षात् परपादेर्भस्त्रादिभ्यः कुसीदसूत्राच्च आवसथात् किसरादेः शितः षडेते ठगधिकारे इति। नाम अस्मिन् ठगधिकारे के शितप्रत्ययाः वर्तन्ते ते प्रत्ययाः एतैः षड्भिः सूत्रैः उच्यन्ते इति अनेन वार्तिकेन ज्ञाप्यते। अयञ्च अस्य वार्तिकस्य अस्माभिः एतावान् अर्थः अत्र दृष्टः। ततः परं तत्र अयमेव विशेषः। इदम् उपसंहरणम् अथवा उपसंहारः अस्य प्रकरणस्य आसीत्। अयम् 11 पाठः वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्य आसीत्। अन्तिमः च पाठः एवञ्च प्रकरणमपि अत्रैव समाप्तिं गतः, सम्पन्नतां गतः। अधुना तावत् अस्माभिः अग्रिमं यत् प्रकरणं वर्तते तस्य आरम्भः क्रियमाणः वर्तते। इदञ्च प्रकरणं तत्र प्राग्द्वितीयप्रकरणम् इति नाम्नापि व्यवह्रियते, यदधिकारप्रकरणम् इति नाम्नापि व्यवह्रियते। भवन्तः प्रकरणस्य आरम्भे तत्र उपरि एव नाम आरम्भः यतः क्रियमाणः वर्तते तत्रापि द्रष्टुं शक्नुवन्ति यत् तत्र ग्रन्थकारः लिखति अथ तद्धितेषु प्राग्द्वितीयप्रकरणं, नाम तद्धितेषु प्राग्द्वितीयप्रकरणमिदम् आरभ्यते। प्राक् हितीय सन्धिकार्यमस्ति अत्र हकारस्य घकारः आगच्छति झयोः न्यतरस्यां वाग्घरिः इति खलु, यथा तद्वदत्र प्राग्द्वितीयप्रकरणं। किमर्थमिदं प्राग्द्वितीयप्रकरणं तदपि अचिरेण ज्ञास्यते। अपि च यदधिकारप्रकरणमपि इदं भवति, यतोहि अत्र उत्सर्गः यः भवति सः भवति यत्। सर्वादौ अस्माभिः अण् इति उत्सर्गः पठितः, प्राग्दीव्यतोण्। तदनन्तरम् अस्माभिः ठक् इति उत्सर्गः पठितः, प्राग्वहतेष्ठक्। इदानीम् अस्माभिः यत् इति उत्सर्गः पठिष्यते, प्राग्हिताद्यदिति सूत्रमारप्स्यते तेन। तर्हि अस्य प्रकरणस्य यदधिकारप्रकरणम् अथवा यदधिकारः इत्यपि नाम भवति, अथवा प्राग्द्वितीयप्रकरणम् इदम् इत्यपि अस्य नाम भवति। एवञ्च प्रकृते तत्र प्रथमं सूत्रं वयम् इदानीम् आरभामहे। सूत्रं च इत्थं भवति। अपि च प्राग्द्वितीयप्रकरणस्यास्य किञ्च अथवा यदधिकारप्रकरणस्यास्य प्रथमः एषः पाठः अत्र आरब्धः भवति इत्यपि अस्माभिः यथापूर्वं यथा सर्वत्र अवधानं कुर्मः अत्रापि अवधानं कुर्यामः। तर्हि तत्र उच्यते सूत्रं प्राग्हिताद्यत्। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं वर्तते प्राक्, तद् अव्ययं वर्तते। तदनन्तरं हितात् इत्यत्र पञ्चमी विभक्तिः वर्तते, एकवचनं च वर्तते। ततः यत् इत्यत्र प्रथमविभक्तिः एकवचनं च वर्तते। त्रीणि पदानि अस्मिन् सूत्रे वर्तन्ते। एवं खलु? अत्र सूत्रस्य अर्थः ग्रन्थकारेण कृतः। पश्यन्तु, तस्मै हितम् इत्यतः प्राक् यदधिक्रियते। तस्मै हितम् इति सूत्रम् अग्रे पठिष्यते। पञ्चमाध्यायस्य प्रथमपादस्य पञ्चमं सूत्रं भवति तस्मै हितम्। तस्मिन् सूत्रे हितशब्दः श्रूयते। अतः तस्मात् हितात् प्राक्, नाम तस्मात् हितात् पूर्वम् इतः च आरभ्य, कुतः? चतुर्थाध्यायस्य चतुर्थपादस्य
ततितमात् सूत्रादारभ्य प्राग्हितं नाम इति न क्षन्तव्यः, तस्मै हितम् इति सूत्रस्य हितम् इति यः शब्दः अथवा इति सूत्रं यद् वर्तते तस्मात् सूत्रात् पूर्वम् औत्सर्गिकः यत् इति प्रत्ययः भवति। तर्हि उत्सर्गेषु वयं तृतीयम् एतं प्रत्ययम् अत्र पठन्तः स्मः। प्रथमः अण्, द्वितीयः ठक्, तृतीयः एषः यत् पठ्यमानः वर्तते। समीचीनम्। अग्रे कथयति। आम्, अस्मिन् सूत्रे तु एतावानेव विशेषः वर्तते। तर्हि एषा स्पष्टता वर्तते यत् इतः अग्रिमेषु सूत्रेषु अस्य अनुवर्तनं भविष्यति। समीचीनम्। अपि च यत्र यत्र तु अपवादाः उक्ताः विशेषेण तत्र तु अपवादानां प्रवृत्तिः भविष्यत्येव, परन्तु यत्र तावत् केवलाः शब्दाः एव उक्ताः तत्र तु अयं यदेव भविष्यति। यथा पूर्वम् अस्माभिः द्वयोः उत्सर्गयोः विषये अपवादव्यवस्था दृष्टा, तद्वद् अत्रापि। ततः किञ्च अत्र ये अधिकाराः मुख्याः पूर्वमपि अनुवर्तन्ते स्म, ते अत्रापि इतः अग्रे विद्यमानेषु सूत्रेषु तेषाम् अत्रापि अनुवर्तनं वर्तते। यथा प्रत्ययः, परश्च, ज्ञाप्रातिपदिकाः, तद्धिताः, समर्थानां प्रथमा द्वा, एतेषाम् अत्रापि सम्बन्धः अनुवर्तनञ्च नितान्तं वर्तते एव इतः अग्रिमेषु सूत्रेषु। सम्यक्। तर्हि एवं रीत्या अधिकारसूत्रं पठित्वा अपि च प्राग्हितीयप्रकरणस्य अथवा यदधिकारप्रकरणस्य परिधिः, तस्य क्षेत्रं कियद् वर्तते, परिधिः कियान् वर्तते इति विज्ञाय वयमिदानीम् अग्रिमं सूत्रं पठितुम् अग्रेसराः भवेम। सूत्रं च अग्रिमं वर्तते एवम्। तद्वहति रथयुगप्रासङ्गम् इति सूत्रे त्रीणि पदानि वर्तन्ते। तद् इति प्रथमं पदं, द्वितीयाविभक्तेः एकवचनान्तं तत्पदं भवति। वहति, वहति इति क्रियापदं भवति। वह इति धातोः, वह प्रापण इति धातोः लट्लकारे प्रथमपुरुषस्य एकवचनं तद् भवति। रथयुगप्रासङ्गम् इति, रथयुगप्रासङ्गम् इति द्वितीयाविभक्तेः एकवचनान्तं रूपं भवति। तर्हि अत्र विग्रहः कर्तव्यः, एवं किल? रथयुगप्रासङ्गम् इत्यत्र विग्रहो वर्तते। रथश्च युगञ्च प्रासङ्गञ्च यथयुगप्रासङ्गानि, यथयुगप्रासङ्गं तावदेव समाहारद्वन्द्वः वर्तते। समाहारद्वन्द्वस्य द्वितीयाविभक्तेः एकवचनान्तम् इदं रूपं भवति। सम्यक्। एवं यतः तद् इत्यस्य अनुवर्तनम् उत्तरसूत्रेषु उपेक्षितम् इति तदिति अत्र पठितं। किञ्च तदिति द्वितीयान्तं, तदेव रथयुगप्रासङ्ग इति द्वितीयान्तं यत् पदं वर्तते तेन द्वितीयान्तेन पदेन सह तस्य सम्बन्धः वर्तते। अतः सूत्रार्थः अत्र अस्माभिः आदौ ज्ञेयः। व्याख्याता किं कथयति तत् पश्यामः। रथादिवहति इत्यर्थे नाम रथं वा युगं वा प्रासङ्गं वा वहति, वह प्रापणे इति अर्थः भवति खलु। इत्यर्थे कथयति द्वितीयान्तात् रथयुग प्रासङ्ग इति त्रयात्, नाम एते त्रयः शब्दाः तत्र द्वितीयान्ततया अपेक्षिताः भवन्ति इति त्रयात् यत् स्यात् इत्यर्थः। नाम यत् इति प्रत्ययो भवति इति सूत्रस्य अर्थो भवति। तद्वहति इत्यस्मिन् अर्थे। समीचीनं। तर्हि तत्र अयं तु अर्थः वर्तते। उदाहरणमग्रे प्रस्तूयते। यत् इति प्रत्ययस्तु
तत्र औत्सर्गिकः अत्र अनुवर्तते, प्रागिताद्यत् इत्यस्मात्। प्रत्ययः परश्च ज्ञाप्रातिपदिकाः तद्धिताः समर्थानां प्रथमाद्वा इत्येतदपि सर्वम् अत्र अनुवर्तते। ततः अत्र उदाह्रियते युग्य इति। तत्र मूले कथयति वत्सानां दमनकाले स्कन्धे यत्काष्ठम् आसज्यते सः नैव, सः प्रासङ्ग, एषा परिभाषा प्रासङ्गशब्दस्य वर्तते, अथवा प्रासङ्गशब्दस्य अर्थः युग्यशब्दविषये मूलेन उक्तं। तद्विषये व्याख्याता कथयन्नस्ति। किं कथयति पश्यन्तु। रथादिवहनकाले रथाः नीयन्ते खलु, तत् प्राप्यन्ते खलु, कथयति कैः, अश्वादिभिः। अतः तत्र कथयति अश्वादिस्कन्धेषु, अश्वः वा वृषभो वा अथवा अन्ये वा गजाः वा, तेषां स्कन्धेषु तिर्यक् यत् काष्ठं, एकः काष्ठविशेषः स च तिर्यक् भवति। तिर्यगवस्थया तत् काष्ठं स्थाप्यते, उच्यते तिर्यक् यत् काष्ठम् ईषत् प्रोतम् आसज्यते, एवं खलु। तत्र प्रोतशब्दस्य कः अर्थः इति चेत् तत्र प्रोतं नाम तत्र सज्जीकृत्य स्थाप्यते। प्रोत इति शब्दस्य खचितम् इत्यपि अर्थः भवति। गुम्फितं, गुम्फितं, सत्यम्, अयम् अर्थः वस्तुतः युज्यते कोशे, गुम्फितार्थोऽपि वर्तते। ईषत् प्रोतम् आसज्यते नाम तदेव, तस्मिन् अधः एका रज्जुः भवति, तां रज्जुं तेषां कण्ठात् संस्थाप्य अपरभागं प्रति नीत्वा, कण्ठे संस्थाप्य अपरभागं नीत्वा तस्य किञ्चित् बन्धनं कुर्वन्ति, तत् स्खालित्यम् अवाप्य ततः न पतेत् इति एतदर्थम्। अतः तत्र तादृशकाष्ठविशेषः यत् रथादिवहनसमये अश्वादिस्कन्धेषु तिर्यक् रूपेण प्रोतावस्थायाम् आसज्यते नाम स्थाप्यते, तद्युगं, तत् किं भवति, युगम् इत्युच्यते। अत्र अस्माकं तत्र पहाडीभाषायां तस्य जुङ्गडा अथवा पञ्जाळी इत्यपि तस्य नाम श्रूयते। अस्तु, तत्तद् प्रान्तभाषायां भाषासु तस्य अन्यानि नामानि अपि भवितुम् अर्हन्ति, भवन्ति चापि। ततः उच्यते तद्युगम्। अग्रे उच्यते तद्वहति इत्यर्थः, तस्य वहनं करोति यः सः युग्यः इति भवति। तर्हि युगं वहति इत्यस्मिन् अर्थे अथवा विग्रहे युग इति द्वितीयान्तात् यत् इति प्रत्ययः भवति, युग य। ततः युग इत्यत्र गकारोत्तरवर्ती यः अकारः तस्य लोपः भवति, युग् य, युग्या। तदनन्तरं सुप्रत्ययः सस्य ऋत्विसर्गे सति युग्यः इति रूपं सिद्धं भवति। इति तु युग्य इति प्रथमः प्रयोगः। इति तु युग्यविषये साक्षात् उक्तं, रथविषये अपि अस्ति खलु। तद् सः प्रयोगः साधितो वा अस्माभिः, नैव। व्याख्यात्र तद्विषये न उक्तं, मूले ततः पूर्वमपि अस्ति खलु उदाहरणं, किं रथं वहति रथ्यः, तत्रापि क्लेशो नास्ति। रथ इति शब्दात् यत् प्रत्ययः भवति तावदेव, रथं वहति इत्यस्मिन् अर्थे थकारोत्तरवर्तिनः अकारस्य यस्येति इत्यनेन लोपः भवति, रथ् य रथ्य, सुप्रत्ययः सस्य ऋत्विसर्गे सति रथ्यः इति रूपं तत्र सिद्ध्यति। सम्यक्। ततः प्रासङ्गशब्दविषये कथयन्नस्ति। मूले यद्यपि रथ्य इत्यपि उदाहरणं साधितं,
तद्विषये व्याख्यात्रा नोक्तं युग्यः इति उदाहरणं साधितं मूले तस्य अर्थः व्याख्यात्रा उक्तः तु युगशब्दस्य तदनन्तरम् उदाहरणसिद्धिः कृता। इदानीं तत्र प्रासङ्गशब्दस्य अर्थः स्वयं मूले उच्यमानः वर्तते ग्रन्थकारेण। किं कथयति? वत्सानां दमनकाले स्कन्धे यत्काष्ठमासज्यते सः प्रासङ्गः तं वहति प्रासङ्ग्यः इति रूपं साधयिष्यते। परन्तु तदेव प्रासङ्गशब्दस्य यः अर्थः उक्तः तस्य स्पष्टता कर्तव्या। व्याख्यातारं पश्यन्तु। दमनकाले इति अग्रे कथयति रथादिवहने सुशिक्षितौ अश्वौ नियुज्य। एवं खलु? रथानां वहने सुशिक्षिताः अश्वाः ये भवन्ति तेषां नियोजनं खलु तत्र क्रियते। सुशिक्षितौ अश्वौ नियुज्य तत्स्कन्धबाह्ययुगे नाम स्कन्धबाह्ययुगं यद्भवति यस्य अस्माभिः गत उदाहरणे पठितं यद् युगान्तरम् आसज्यते अन्यत् एकं युगान्तरं तत्र स्थाप्यते दार्ढ्याय। परन्तु तत् किं निमित्तं कथयति? आसज्यते तस्मिन् अशिक्षिताः अश्वादयः वहनशिक्षणार्थं नियुज्यन्ते सः प्रासङ्गः इत्यर्थः। एवं खलु न? तत्र मूले तु किमुक्तं? साक्षात् दमन इति उक्तं, नाम दमनकाले इति। परन्तु इदानीं दमनशब्दस्य अत्र साक्षात् अर्थः नाम तत्र वस्तुतः बहवः अर्थाः भवन्ति। कन्दवृक्षः, वीरः इत्यादयः अर्थाः तत्र दृश्यन्ते। अपि च पुष्पविशेषोऽपि भवति। दण्डः इत्यपि तत्र उच्यते। तत्र दमनकालः नाम तत्र साक्षात् दण्डः नाम अत्र दमनशब्देन तेषां कार्यविशेषः यतैः क्षेत्रेषु कर्षणादिकं क्रियते अथवा रथादिनां वहनं क्रियते इत्यादि कार्यविशेष एव दमनशब्देन अत्र ग्राह्यः तावदेव। अतः नाम मूले या व्याख्या कृता नाम वत्सानां दमनकाले स्कन्धे यत्काष्ठमासज्यते सः प्रसङ्गः तद्विषये व्याख्यात्रा इतोपि स्पष्टीकरणं क्रियमाणं वर्तते। नाम रथादिवहने सुशिक्षितौ अश्वौ नियुज्य नाम यौ अश्वौ सुशिक्षितौ वर्तेते मार्गात् बहिः न गच्छतः एवं किल तादृशौ अश्वौ नियुज्य तत्स्कन्धबाह्ययुगे नाम ताभ्याम् उह्यते अथवा तेषां बाह्यः भवति यः युगः नैव यत् युगं तस्मिन् युगे युगान्तरमासज्य नाम अन्यत् एकं युगान्तरं तत्र स्थाप्यते। तस्मिन् अशिक्षिताः अश्वादयः योज्यन्ते। किं निमित्तं? वहनशिक्षणार्थं नियुज्यन्ते सः प्रासङ्गः इत्यर्थः। नाम शिक्षिताः ये अश्वाः तैः शिक्षितैः एव अश्वादिभिः सह ते ये अशिक्षिताः अश्वादयः ये वर्तन्ते तान् अशिक्षितान् अश्वान् शिक्षितैः अश्वैः सह योजयन्ति। एवं खलु? तर्हि तत्र सः प्रासङ्गः इत्युच्यते। तत्र व्याख्यातुः अपि उदाहरणं ददाति। प्रासङ्गो न युगायुगे इत्यमरः। नाम प्रासङ्ग इति शब्दः युग अयुगे नाम युगमार्थे अपि भवति अयुगमार्थे अपि भवति इति उच्यते अमरकोशे। सम्यक्। तर्हि तत्र उदाह्रियते किं? तं वहति प्रासङ्ग्यः नाम तं नामकं प्रासङ्गं वहति इति सः प्रासङ्ग्यः भवति इति उच्यते। तर्हि इमानि त्रीणि रूपाणि अत्र साधितानि वर्तन्ते। तद्वहति रथयुगप्रासङ्गम् इत्यादीनि। सम्यक्।
एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अत्र सकृत् पश्यामः। धुरो यड्ढकौ इति सूत्रम्। तत्र धुरो यड्ढकौ इति प्रथमं पदं वर्तते धुरः। धुर् इति शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति धुरः। यड्ढकौ, यत् च ढक् च, यड्ढकौ इतरेतरयोगद्वन्द्वः। तत्र एतत् सूत्रं प्रति तद्वहति रथयुगप्रासङ्गम् इत्यस्मात् सूत्रात् तद्वहति इति पदद्वयम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमात्वा इत्येतच्च सर्वम् अत्र अनुवर्तते। ततः सूत्रार्थः, व्याख्यात्रसूत्रार्थः अस्ति उच्यमानः। धुर् शब्दात्, तत्र रेफः अकाररहितः अस्ति धुरशब्दात् इत्यत्र। यदि भवतां सम्यक् अस्ति पङ्क्तिः तर्हि उत्तमम्, अन्यथा अत्र हल्लन्तत्वेन पठनीयः रेफः। धुरशब्दात् द्वितीयान्तात्, नाम कीदृशात् द्वितीयान्तात्, वहति इत्यर्थे यत् ढक् च स्यादित्यर्थः। नाम यत् अथवा ढक् प्रत्ययः भवति इति अर्थः। कथयति यड्ढयम् इति पाठान्तरं, नाम अत्र पाठान्तरमपि दृश्यते, यड्ढयम् इत्यपि दृश्यते। समीचीनं। ततः तत्र रूपम् अस्माभिः साधनीयं वस्तुतः। धुर्यः धौरेयः, यत् प्रत्ययपक्षे धुर्यः, ढक् प्रत्ययपक्षे धौरेयः। समीचीनं। तर्हि तत्र धुरं वहति इति विग्रहे वस्तुतः धुर् इति शब्दे यः उकारः वर्तते तस्य उकारः दीर्घः प्राप्नोति। केन? हलिच, तदेव कथयति हलिच इति दीर्घे प्राप्ते। एवं खलु? ऋवोरुपधायाः दीर्घः भवति यदा हल् परतः भवति तदा, ऋवोरुपधायाः इकः दीर्घः भवति यदा हल् परतः भवति तदा। तत्र ध्रुवीहिंसायां कथयति अग्रे, नाम कथं धुर्शब्दः सिद्ध्यति। ध्रुवीहिंसायाम् इति धातुः भवति, ईदित् धातुः, धुर्व इति अवशिष्यते। तत्र भ्राजभासधुर्विद्युतोर्जीप्रूजूग्रावस्तुवः क्विप् इति तृतीयाध्यायस्य द्वितीयपादस्य 77-शततमेन सूत्रेण क्विप् प्रत्ययः वर्तते। तस्य सर्वलोपः भवति। सम्यक् तदेव व्याख्याता कथयन्नस्ति। भ्राजभासे इत्यादिना क्विप्, ध्रुवी क्विप्, ध्रुवी इत्यस्य ध्रुव अवशिष्यते, ध्रुव क्विप् कथयति। राल्लोपः इति लोपः, राल्लोपः इत्यनेन सूत्रेण वकारस्य लोपः भवति, धुर् इति अवशिष्यते। सम्यक्। तस्य अर्थं कथयति। अश्वादिस्कन्धबाह्यप्रदेशः युगावयवः धूः इति। अश्वादिस्कन्धबाह्यप्रदेशः युगावयवः भवति। अश्वादिस्कन्धे वाह्यते, नाम स्थाप्यते अथवा तैः यः नीयते यत् युगं, तस्य युगस्य अवयवः भवति। मध्ये कः?
धूः स्त्रियां स्त्रीलिङ्गे भवति अयं शब्दः धूः इति अर्थः उक्तः। ततः कथयति धुर्शब्दात् यति यत् प्रत्ययः केन धुरो यड् ठकौ इत्यनेन यतः पक्षे यत् यदा परतः भवति तदा यति हरिच इति दीर्घे प्राप्ते नाम हरिच इत्यनेन दीर्घः प्राप्तः भवति। दीर्घे प्राप्ते सति इत्यर्थः नाम दीर्घे प्राप्ते सति अग्रिमं सूत्रम् आरभ्यते इत्यर्थः। अग्रिमं च सूत्रं भवति एवं न भकुर्च्छुराम् इति सूत्रे द्वे पदे स्तः। न इति एकं पदम् अव्ययपदं भवति। भकुर्च्छुराम् इति षष्ठीविभक्तेः बहुवचनान्तं रूपं भवति। तत्र भञ्च कुर्च छुर्च भकुर्छुरः एवं खलु तेषां भकुर्छुराम् एवम् इतरेतरयोगद्वन्द्वः अत्र भवति। षष्ठीविभक्तेः बहुवचनान्तम् इति उक्तमेव। व्याख्याता कथयति पश्यन्तु। र्वोरुपधायाः इत्यतः उपधायाः अर्थात् र्वोरुपधाया दीर्घ इकः इत्यस्मात् सूत्रात् उपधायाः इति अनुवर्तते। सम्यक् कथयति इत्यतः उपधायाः इति दीर्घः इति च अनुवर्तते। दीर्घः इत्यस्यापि अत्र अनुवर्तनं भवति। तदाह भस्येत्यादिना सूत्रार्थं पश्यन्तु। भस्य कुर्छुरोः च उपधायाः दीर्घः न स्यात्। न इति निषेधवाचकस्तु अत्रैव वर्तते। नाम तादृशः भसंज्ञकः किमुक्तं भस्य कुर्छुरोः च उपधायाः दीर्घो न स्यात्। नाम तादृशः कश्चन शब्दः यः भसंज्ञकः भवति तस्य उपधायाः दीर्घः न भवति हलिच इत्यनेन। अपि च कुर्छुर् एतौ यदि क्वापि द्वौ श्रूयमाणौ वर्तेते तर्हि अनयोः अपि दीर्घः न भवति हलिच इत्यनेन। सम्यक् तर्हि प्रकृते धुर् य इत्यवस्थायां हलिच इत्यनेन दीर्घः प्राप्यमाणः वर्तते। धुर् इत्यत्र रेफात् पूर्वं विद्यमानः यः उकारः तस्य एवं किल तस्य यदि दीर्घः स्यात् तर्हि तत्र अनिष्टं रूपं भविष्यति। धुर्यम् अपेक्षितं धुर्यः इति प्रयोगः अपेक्षितः धूर्यः इति भविष्यति। तत्र एतेन निषेधः उच्यते। अयं भसंज्ञकस्य नाम भस्य उपधायाः दीर्घस्य निषेधस्य उदाहरणं। यतः यत् प्रत्ययः परतः वर्तते अतः यचिभम् इत्यनेन सूत्रेण धुर् इत्यस्य भसंज्ञा अस्ति एव। अतः अस्य उपधायाः यः दीर्घः प्राप्तः तस्य दीर्घस्य निषेधः अत्र उच्यते तावदेव। समीचीनम्। एवमेव अस्य अन्यानि उदाहरणानि नाम न भकूर्छुराम् इत्यत्र तत्र कुर् इत्यस्य उदाहरणं कुर्यात् इति पठिष्यामः वयम् अग्रे तिङन्ताधिकारे। डुक्रियकरण इति धातोः आशीर्लिङ्गलकारे कुर्यात् इति भवति। एवं खलु। अपि च छुर् इति धातोः छुर्यात् इति रूपं च तत्र अपरं वयं पठिष्यामः। तत्रापि हलिच इत्यनेन दीर्घः प्राप्तः भवति परन्तु एतेन न भकुर्छुराम् यथा कुर्यात् इति तत्र कुर् इति श्रूयते खलु छुर्यात् इति तत्र छुर् इति श्रूयते खलु। अतः तत्रापि उकारयोः दीर्घः यः प्राप्तः भवति तस्य दीर्घस्य निषेधः एतेन अस्माभिः तत्र स्मरिष्यते। भस्य दीर्घस्य निषेधस्य तु उदाहरणम् अत्र पठितम् अस्माभिः धुर्यः इति।
समीचीनं। धुर् या धुर्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति धुर्यः इति रूपं सिद्धं भवति। ढकः पक्षे धुर् ढक् धुर् एय धुर् एय इत्यवस्थायां ढकः कित्वात् यस्येति च इत्यनेन क्षन्तव्यः तद्धि नैव किति च इत्यनेन सूत्रेण आदिवृद्धिः भवति। धौर् नाम धकारोत्तरवर्तीयः उकारः तस्य वृद्धित्वेन औकारः तत्र लब्धो भवति। धौर् एय धौरेय ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति धौरेयः इति रूपं तत्र सिद्धं भवति। सम्यक्। कथयति अग्रे व्याख्याता धूर्वहे धूर्यधौरेय धुरीणाः इत्यमरः नाम धूर्यधौरेय धुरीणः एतादृशाः अन्येपि तत्र पर्यायशब्दाः उक्ताः वर्तन्ते। धुरं वहति इति धुर्यः तो धौरेयः इति रूपद्वयम् अत्र अस्माभिः साधितं। धुरशब्दस्य अर्थः पूर्वमपि दृष्टः इति एतावान् विशेषः। धुरो यड्ढकौ न भकुर्च्छुराम् इत्यत्र च भवति इति अनयोः सूत्रयोः च भवति। अधुना अग्रिमं सूत्रम् अस्माभिः पठ्यते। तच्च वर्तते एवं खः सर्वधुरात् इति। सूत्रे द्वे पदे स्तः। खः इति एकं पदं प्रथमाविभक्तेः एकवचनान्तं भवति। सर्वधुरात् इति सर्वधुर इति शब्दस्य पञ्चमी विभक्तेः एकवचनान्तम् इदं रूपं च भवति। प्रकृते तद्वहति रथयुगप्रासङ्गम् इत्यस्मात् सूत्रात् वहति इत्यस्य अनुवर्तनं भवति। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा एते च अधिकाराः अत्र अनुवर्तन्ते। सम्यक्। व्याख्याता कथयति सर्वाधूः सर्वधुरा पूर्वकालैकसर्वजरत्पुराणनवकेवलाः समानाधिकरणेन इति तत्पुरुषः तत्सूत्रमस्माभिः पूर्वं पठितम्। यतः तस्मिन् सूत्रे सर्वशब्दः अन्तर्भवति यतः तत्र कर्मधारयः उच्यते तत्पुरुषः समानाधिकरणसमासः समानाधिकरणः कर्मधारयः तत्पुरुषसमासः इत्यर्थः। सम्यक्। सर्वधुरा ततः कथयति ऋक्पूः इति समासान्तः अतः ऋक्पूरब्धूः पथामानक्षे धुरन्तता वर्तते खलु। ऋक्पूरब्धूः धुर अपि धुर अस्य अन्ते वर्तते अतः समासान्तप्रत्ययो भवति। सर्वाधुः सर्वधुरा कथयति परवल्लिङ्गम् इति स्त्रीत्वात् टाप्। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः अत्र परशब्दः धुरशब्दः स च स्त्रीलिङ्गे भवति। अतः स्त्रीत्व तत्र द्वन्द्वे अत्र परस्य एव लिङ्गं पुरस्कृत्य अत्र टाप् भवति अदन्तत्वात्। समासान्तः अच प्रत्ययः कृतः खलु ततः अदन्तत्वात् अजाद्यतष्टाव् इत्यनेन टाप् प्रत्ययः भवति। सर्वधुरा इति शब्दः सिद्धः भवति। सम्यक्। अग्रे गच्छति इह तु शब्दस्वरूपापेक्षया नपुंसकनिर्देशः। तर्हि कथं सर्वधुरात् इत्युक्तं सूत्रे स्त्रीलिङ्गे खलु अयं शब्दः भवति। तर्हि खः सर्वधुरायाः इति खलु वक्तव्यम् इति चेत् शब्दस्वरूपापेक्षया नाम शब्दस्वरूपम् अत्र अध्याहृत्य नाम तद् नपुंसकलिङ्गे भवति। अतः नपुंसकलिङ्गे एव सर्वधुरशब्दः अत्र स्वीकृतः तस्य पञ्चम्यन्तं प्रयुक्तं। ततः तत्र सूत्रार्थः उच्यते अग्रे व्याख्यात्रा। सूत्रार्थः च वर्तते एवं द्वितीयान्तात् सर्वधुरा शब्दात्। कः शब्दः सर्वधुरा इति कीदृशः द्वितीयान्तः। कथयति वहति इत्यर्थे खः स्यादित्यर्थः।
एवं किल? तर्हि सर्वधुरां वहति इति विग्रहः अत्र अस्माभिः कर्तव्यः। इत्यस्मिन् विग्रहे अत्र खप् प्रत्ययः एतेन सूत्रेण कर्तव्यः। समीचीनं। तर्हि सर्वधुरा अपि च ख प्रत्ययः उक्तं खलु, खः सर्वधुरात् इति। खप् प्रत्ययः भवति। खप् प्रत्यये सति अत्र वस्तुतः धुरो यड्ढकौ इत्यस्य प्राप्तिः भवति, परन्तु तं प्रबाद्य प्रकृते खप् प्रत्ययः भवति, परन्तु तस्य प्राप्तिः इति वक्तुं न शक्यते। यतः धुरो यड्ढकौ इत्यनेन तु धुर् शब्दादेव यत् प्रत्ययः अपि च ढक् प्रत्ययः उच्यते। सर्वधुरा इति तु वस्तुतः धुरान्तशब्दः, अच् प्रत्ययान्तः, समासे समस्तपदञ्च धुरान्त नाम तदेव। अतः गतसूत्रात् तत्र प्राप्तिरेव न इत्येव वक्तव्यं। पार्थक्येन सर्वधुरशब्दात् अत्र सर्वधुरां वहति इत्यस्मिन् अर्थे खप् प्रत्ययः विधेयः। सर्वधुरा ख, तस्य स्थाने आयनेयीनीयः फडः जघां प्रत्ययादिनाम् इत्यनेन सूत्रेण ईनादेशः भवति। सर्वधुरा ईन, यस्य चैत्यनेन आकारस्य लोपः भवति। सर्वधुर् ईन, सर्वधुरीन, ततः नकारस्य णत्वं भवति। सर्वधुरीण, सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सर्वधुरीणः इति रूपं तत्र सिद्धं भवति। अग्रे गच्छति। सर्वधुरां वहतीत्यर्थः। रूपसिद्धिः अस्माभिः कृता एव। अग्रे कथयति, स तु सर्वधुरीणो यः भवेत् सर्वधुरावहः इत्यमरः। नाम कोशे अस्य अर्थः उक्तः वर्तते, निर्वचनं कृतं वर्तते। नाम सः सर्वधुरीणः भवेत् यः सर्वधुरावहः भवति इति। नाम सर्वधुराः आवहति यः सः सर्वधुरीणः भवति इति। तर्हि सर्वधुरा इत्यस्मात् शब्दात् खः सर्वधुरात् इत्यनेन सूत्रेण खप् प्रत्यये सति सर्वधुरीणः इति रूपं सिद्ध्यति इत्यर्थः। समीचीनम्। एतावानेव विशेषः अस्मिन् सूत्रे भवति। सम्यक्। ततः अग्रिमं सूत्रम् अत्र वर्तते। तदित्थम् एकधुरा लुक् च इति व्याख्यायां किञ्चित् दोषः जातः अस्ति, सः परिष्करणीयः। एकधरात् इति जातं वर्तते, तत्र उकारः योजनीयः। यदि भवतां व्याख्यायां सम्यक् अस्ति तर्हि चिन्ता नास्ति। एकधुरात् इति प्रथमं पदं वर्तते सूत्रे, पञ्चमी विभक्तेः एकवचनान्तं भवति। लुक् इति द्वितीयं पदं वर्तते, प्रथमान्तं। च इति अव्ययपदं भवति। प्रथमं पदं तु पञ्चम्यन्तम्, एकधुरात् इति। प्रकृते एकधुरात् इत्यस्मात् क्षन्तव्यः, तत्र खः सर्वधुरात् इत्यस्मात् सूत्रात् खः इत्यनुवर्तते। तद्वहति रथयुगप्रासङ्गम् इत्यस्मात् सूत्रात् तद्वहति इत्यनुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतेषां च अत्र अनुवर्तनं भवति। कथयति व्याख्याता, एकधुराशब्दात् द्वितीयान्तात् वहति इत्यर्थे खः स्यात्, नाम खप् प्रत्ययो भवति इति। पक्षे लुक् इत्यर्थः, पक्षे तस्य खप् प्रत्ययस्य लुगपि भवति एतेनैव।
तर्हि खप् प्रत्ययविधायकमपि इदं सूत्रम् अपि च लुग्विधायकमपि इदं सूत्रं भवति इति। एवं खलु। तर्हि तत्र उदाह्रियते एकदुह्रीणः एकदुह्र इति। नाम यस्मिन् पक्षे खप् प्रत्ययः भवति तत्र तु एकदुह्रीणः इति भविष्यति। एकदुरां वहति इत्यर्थः। एकदुरां वहति इत्यस्मिन् अर्थे एकदुराशब्दात् खप् प्रत्यये सति ईनादेशः आलोपः यस्य चेत्यनेन एकदुर् ईन एकदुरीण अणत्वम् एकदुह्रीण सुप्रत्ययः सस्यरुत्वविसर्गे सति एकदुह्रीणः इति रूपं सिद्धं भवति। एवं खलु। ततः पक्षे तत्र लुगपि उक्तः खलु। वा न वा? तर्हि लुकः पक्षे नाम तत्र प्रत्ययः लुप्तः भवति। तत्र उदाह्रियते एकदुरः। एवं खलु। परन्तु एकदुरः इति यदि उच्यते तर्हि तत्र आकारः यः तस्य आकारस्य अकारत्वेन श्रवणं कथम् इति जिज्ञासा जायते खलु। एकदुरीण इति तु साधितं, परन्तु एकदुरः यथा एकदुरा इति तावन्तात् खलु अं विहितः अस्माभिः। एवं किल। तर्हि तत्र एकदुरा लुक् च नाम एवं तदेव तत्र पूर्वं सूत्रं पठितम् अस्माभिः किं लुक् तद्धितलुकि लुकि सति तद्धितलुकि सति स्त्रीप्रत्ययस्य लुक् भवति इति पूर्वं पठितमासीत्। किं लुक् तद्धितलुकि तेन सूत्रेण अत्र लुकः पक्षे स्त्रीप्रत्ययस्यापि लुक् भवति। समासान्तः अप्रत्ययस्तु भवत्येव पूर्वं यथा उक्तं तद्वत् तया रीत्या एव सर्वधुर इत्यत्र यथा उक्तं। परन्तु स्त्रीप्रत्ययः यः टाप् तस्य टापः अत्र लुक् भवति। केन? लुक् तद्धितलुकि इत्यनेन। एतेन व्याख्यात्रेण स्मारितं व्याख्यान्तरं दृष्टं तदा स्मृतिपथम् आयातम्। एवं खलु। अतः धुर सुप्रत्ययः सस्यरुत्वविसर्गः सति एकदुरः इत्येव रूपं तत्र पक्षे भवति। पक्षे अर्थात् यस्मिन् पक्षे खप् प्रत्ययः न भवति, खप् प्रत्ययस्य लुक् भवति इति इत्यर्थः। अर्थस्तु उभयोः समानः, एकदुरां वहति इत्येव। सम्यक्। एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। तच्च भवति शकटादण् इति। तत्र शकटात् इति एकं प्रथमं पदं भवति, पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनम्। अण इति प्रथमान्तं भवति। तत्र तद्वहति रथयुगप्रासङ्गम् इत्यस्मात् सूत्रात् वहति इत्यनुवर्तते, तद् इत्यपि अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्यपि च अनुवर्तते। सूत्रार्थः व्याख्यात्र अस्ति क्रियमाणः। किं कथयति पश्यन्तु। द्वितीयान्तात् शकटशब्दात् वहति इत्यर्थे अण स्यादित्यर्थः यतोपवादः इत्युच्यते। औत्सर्गिकः यत् अत्र प्राप्तः भवति तस्यायम् अपवादो भवति इति। समीचीनम्। अतः तत्र शकट् अण् आदिवृद्धिः शाकट अलोपः यस्य चेत्यनेन शाकट् अशाकट सुप्रत्ययः सस्यरुत्वविसर्गे सति शाकटः इति रूपं सिद्धं भवति। शाकटो गौः
शकटं नाम तदेव काष्ठेन निर्मितं तत्र यानविशेषः इति वक्तुं शक्यते। यच्च गोभिः अथवा वृषभैः उह्यते इति एतावानेव विशेषः शकटादन इति सूत्रगतः भवति। ततः अग्रिमं सूत्रं वयं पश्यामः। अधुना अग्रिमं सूत्रं वर्तते हलसीराठक् इति। सूत्रे हलसीरात् इति एकं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं तद् भवति। ठक् ठक् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। ततः सूत्रस्य पदच्छेदं पश्यामः। हलश्च सीरञ्च, हलसीरं समाहारद्वन्द्वः भवति, तस्मात् हलसीरा हलसीरात् इति शब्दद्वयम् अत्र विवक्षितं। ठक् प्रत्ययः अत्र विधीयमानः वर्तते, प्रथमान्तं च तत्पदं ठक् इति भवति। प्रकृते तद्वहति रथयुगप्रासङ्गम् इत्यस्मात् सूत्रात् तद्वहति इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इति एते च अधिकाराः लभ्यन्ते। ततः सूत्रार्थः व्याख्यात्रा अस्ति उच्यमानः। किं कथयति पश्यन्तु। आभ्यां नाम हल् इति शब्दात् सीर इति शब्दात् च द्वितीयान्ताभ्यां वहति इत्यर्थे ठग् इत्यर्थः नाम तद्वहति इत्यस्मिन् अर्थे ठक् प्रत्ययो भवति इत्यर्थः। तत्र रूपं दत्तं नाम अयमपि औत्सर्गिकस्य यतः अपवादो भवति। तत्र उच्यते, मूले पश्यन्तु, हलं वहति हालिकः, एवमेव सीरं वहति सैरिकः। हलशब्दात् ठकि सति अन्यां प्रक्रियां वयं जानीमः। इकादेशः आदिवृद्धिः अलोपः, हालिकः। सीरं वहति सैरिकः। सीर अपि तत्र हल इति शब्दस्य एव, हलशब्दस्य एव पर्यायशब्दः दृश्यते। समीचीनं। तर्हि एतद् रूपद्वयम् अत्र भवति सिद्धं। सम्यक्। ततः अग्रिमं सूत्रं वयं पश्यामः। अस्मिन् सूत्रे तु एतावानेव विशेषः अस्ति। अग्रिमं सूत्रं वर्तते संज्ञायां जन्याः इति। संज्ञा इत्यस्य सप्तमी विभक्तेः एकवचनान्तं रूपं भवति संज्ञायां। सम्यक्। द्वितीयं पदं वर्तते जन्याः। जन्याः इति पञ्चम्यन्तं। समीचीनं। पञ्चमी विभक्तेः एकवचनान्तं। प्रथमान्तम् इति वक्ष्यते, प्रतिपादयिष्यते। अग्रे क्वचित् व्याख्यायां पश्यामः, द्रक्ष्यामः। अस्तु। प्रकृतसूत्रं प्रति तद्वहति रथयुगप्रासङ्गम् इत्यस्मात् सूत्रात् तद्वहति इत्यनुवर्तते। ततश्च औत्सर्गिकः यत् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् इति एते च अधिकाराः अत्र लभ्यन्ते। ततः तद्धिताः समर्थानां प्रथमाद्वा इत्यपि। सूत्रार्थः व्याख्यात्रा अस्ति क्रियमाणः। कथयति किं? जनीशब्दात् द्वितीयान्तात्, नाम कीदृशः शब्दः? द्वितीयान्तः। वहतीत्यर्थे यत् स्यात्, नाम यत् इति प्रत्ययः स्यात् संज्ञायाम् इत्यर्थः, संज्ञायां गम्यमानायां।
सम्यक्। तत्र जनी इति शब्दस्य अर्थं कथयति मूले, तत्र व्याख्याता इङ्गितं करोति जनी वधूरिति। मूले पश्यन्तु, जनी वधूः। वधूः इत्यस्य च शब्दस्य वयम् अर्थं जानीमः। तस्याः कृते जनी इत्यपि उच्यते। तत्र व्युत्पत्तिं कथयति व्याख्याता। जायते अस्यां गर्भः, यस्यां गर्भः जायते सा जनी भवति, का वधूः कथयति इत्यर्थे। जनिघसिभ्याम् इति जनधातोः इणि इण् प्रत्ययः विधीयते। एवं खलु। तत्र औणादिकः प्रायः अयं प्रत्ययः। इदं सूत्रं च यद् व्याख्यातः उच्यमानं वर्तते, येन इण् इति प्रत्ययः अत्र उच्यमानः वर्तते। अग्रे कथयति, का स्थितिः जाता? जन् इण् जन् इ। एवं कथयति जनिवध्योश्च इति वृद्धिप्रतिषेधे जन् इण् भवति खलु। तर्हि जनिवध्योश्च अनेन सूत्रेण किम् उच्यते? इदं तु सूत्रम् अष्टाध्याय्याः एव सूत्रं खलु। जनिवध्योश्च अर्थात् जनिवधि इत्येतयोः चीणि कृति ङिणिति यदुक्तं तन्न भवति। तत्र किम् उक्तं तदर्थं ततः पूर्वं प्राक्तनं सूत्रं तत्र द्रष्टव्यं भवति, तेन किमुच्यते इति। पूर्वं तत्र उपधायाः वृद्धिप्रसङ्गो भवति, वृद्धिः न भवति इति। अतः प्रकृते अपि तदेव जन् इति वर्तते खलु, तत्र अतोपधायाः इत्यनेन उपधावृद्धिः प्राप्नोति वा न वा? तथा चेत् जानि इति स्यात्, परन्तु जनिवध्योश्च इत्यनेन वृद्धिप्रतिषेधः क्रियते। अतोपधायाः इत्यनेन प्राप्यमाणः वृद्धिः जकारोत्तरवर्तिनः अकारस्य स्थाने यः वृद्धिः प्राप्ता भवति तस्याः वृद्धेः निषेधः उच्यते। एवं खलु। अतः कथयति वृद्धिप्रतिषेधे। तर्हि का स्थितिः अस्ति इतोपि? जन् इ जनि इति खलु लब्धं। कथयति कृदिकारादत्तिनः इति ङीषि। एतच्च वार्तिकमस्माभिः तत्र स्त्रीप्रत्ययप्रकरणे पठितं वर्तते। इति ङीषि जनीशब्दस्य निष्पत्तेरिति भावः। नाम जनीशब्दः एवमेवं रीत्या सिद्ध्यति। जनि ततः सुप्रत्ययः हल्ङ्यादिनसोर्लोपे सति जनीशब्दः सिद्ध्यति, तस्सः निष्पन्नः भवति शब्दः इत्यर्थः। तत्र कोशप्रामाण्यमपि ददाति। समाः स्नुषा जनीवध्वः इत्यमरः। नाम वधूशब्दस्य पर्यायशब्देषु जनीशब्दोऽपि कोशे दृश्यते, अतः तस्य व्युत्पत्तिम् एवम् अवगच्छन्तु इति। अग्रे उच्यते वहन्ति इत्यस्य विवरणं प्रापयन्ति इति। मूले पश्यन्तु, तां वहन्ति, तां कां? जनीं वहन्ति। वहन्ति अर्थात् प्रापयन्ति। ये ते जन्याः क्व प्रापयन्ति? वरगृहम् इति शेषः, न वरगृहं प्रति प्रापयन्ति इति। ते जन्याः। एवं खलु। जन्याः इति अग्रे कथ्यते। जामातुर्वयस्याः इति शेषः, नाम जामातुर्वयस्याः ये भवन्ति, मित्राणि बान्धवः अथवा परिचिताः अथवा परिचारकाः ये भवन्ति, जामातुः। शिबिकायां ताम् उपवेश्य उत्थाप्य च नयन्ति खलु, ते भवन्ति जन्याः। यथा ते वहन्ति तां शिबिकायाः भागचतुष्टये, शिबिकां भागचतुष्टये स्थित्वा शिबिकाम् उत्थाप्य तां नयन्ति इत्यर्थः। अतः ते जन्याः भवन्ति। तर्हि प्रकृतसूत्रे तदेव जन्याः इति वस्तुतः शब्दः निपात्यते यत् प्रत्ययान्तः। अग्रे कथयति जन्याः स्निग्धाः वरस्य ये, स्निग्धाः नाम स्निग्धजनाः ये वरस्य भवन्ति,
नाम वरस्य तदेव सुहृदः मित्राणि वा अथवा तस्य कर्मकरविशेषाः ते जन्याः भवन्ति इति अमरकोशे अपि उच्यते इत्यर्थः। सम्यक्। अतः वस्तुतः तदेव जन्याः इति सूत्रे पञ्चम्यन्तम् अपि वक्तुं शक्यते, परन्तु निपातनचर्चा तु अत्र नास्ति, अतः प्रथमा न युज्यते, पञ्चम्यन्तता एव तस्य ग्राह्या इति अत्र मन्तव्यम्। तर्हि जन्याः इति रूपं साधितम्, एतावान् च विशेषः एतत् सूत्रगतः अत्र वर्तते। अत्रैव च अस्य पाठस्य उपसंहरणं वयं कुर्मः। अग्रिमं पाठम् अग्रे पठिष्यामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्माकं क्रमे तद्धितेषु प्राग्धितीयप्रकरणस्य अथवा यदधिकारप्रकरणस्यास्य प्रथमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।